गणेशपुराणं क्रीडाखण्ड द्विचत्वारिंशोऽध्यायः। काशीस्थ षट्पञ्चाशत् विनायकाः। गृत्समद उवाच ज्ञात्वा पराक्रमं तस्य वक्रतुण्डस्य दैत्यराट् अययौ धैर्यमालम्ब्य योद्धुमस्त्रैर्गजाननम् शिवं स्मृत्वा च मन्त्रं च वह्निदेवतमादरात् अभिमन्त्र्ये शरं तेन तत्याज स विनायके अग्निज्वाला भयाद्देवा देवपृष्ठमथगमन् ततो विनायको मुञ्चत् पर्जन्यास्त्रं हि सर्ववेत् करेशुण्डामितधाराः प्रादुरा संस्ततक्षणात् शान्तभूत्तत्क्षणात् वह्निस्ततो दैत्योरुषान्वितः मारुतास्त्रं शीघ्रजवं वृष्टिमारणमासृजत् चकम्पे धरणीवृक्षा गिरय पतितभुवि तदस्त्रेण महामेघाः क्षयं नीता क्षणार्धतः पर्वतास्त्रं ततो देव आविश्चक्रे मनोबलात् सर्वत्र पर्वतजाताः कुण्ठतामगमच्छतत् विलीने मारुतास्त्रे तु रौद्रमस्त्रं ततो सृजत् तस्मिन् विमुच्यमाने तु वक्रतुण्डोऽप्यवासृजत् ब्रह्मास्त्रं तन्निवृत्त्यर्थम् अगात्सैन्यं हि भस्मसात् परस्परमयुध्येताम् अस्त्रे ते बहुवासरम् तयो सङ्घट्टनाद्वह्निर्न्यपतद्धरणीतले तेन दग्धाञ्जनान् ज्ञात्वा केशाभ्यां वारितेषु भे अमात्यान ब्रवीद्दैत्यो ज्ञात्वोत्कृष्टं विनायकम् तेनाभियुध्य तां सर्वैर्भुक्त्वा यामि पुनारणम् ततमात्य सर्वसैन्यैर्विनायकमयोधयन् विनायको गतश्चिन्ताम् एकाकित्वात्तत्क्षणात् षट्पञ्चाशन्मितमूर्तेश्चकारासौ स्वतेजसा नानालङ्कारसंयुक्ता नानामाला विभूषिताः सर्वे दिव्याङ्गदाङ्गास्ते सर्वे शशिविभूषणाः केचिच्चतुर्भुजा केचित् षड्भुजा दशहस्तकाः सिंहारूढा बर्हिगताः केचिन्मूषकवाहनाः सर्वे च युयोधुस्तत्र धारयन्तोरिसैनिकान् केषाञ्चित्रोट्टितपादाः केषाञ्चिन्मस्तका अपि केषाञ्चिद्बाहवो भिन्ना जानुभुजङ्गोदराणि च हुङ्कारेणैव गर्जन्तः केचिच्च शरणं ययुः केचित् पलायनपरा ययुर्जीवनहेतवे केचित् प्रहारं कुर्वन्तो
मम्रो सम्मुखमेव च ते तो स्वर्गं गतभेजोर्भोगानप्सरसोऽपि च वाजिनश्च रथनागा वाम्ये उष्ट्राण्यनेकशः नानाशस्त्राहतापेतो खण्डदेहा गतासवः अश्रुघ्नद्य प्रादुरासन् केशशैवलशोभिताः आचूरिकासि मत्स्ये भन्नक्रीखेटककच्छपैः रुण्डाब्जैश्च वसाफेनैर्मेदकर्दमसञ्चयैः चापशस्त्रैरस्तिबकैश्चर्मपेशीसुधर्दुरैः भल्लकाद्यैः शुशुभिरे मनस्विहृदयप्रियाः भुक्त्वा गत्य ददर्शाथ सर्वं तद्धरणमण्डलम् सर्वस्मिन्निहते सैन्ये ततो दैत्योऽतिदुःखितः सस्मार मनसा वाक्यं यदुक्तं शूलपाणिना वरदानस्य समये जयस्ते शक्तिसम्भवात् अयमेव भवेत् किं नु बालकशक्तिसम्भवः यदुत्कटं बलं दृष्टम् अस्मिन् त्रैलोक्ये सारभृत् कालोऽपि नैनं विजयेत् तत्र चान्यस्य का कथा एवं मनसि कृत्वा स एकाकित्वापपाल च वक्रतुण्डो गतश्चिन्तां न हन्तव्यो रिपुपलन् देवेभ्यो न मृतिश्चास्य यथायं शङ्करो ब्रवीत् तस्माद् योगात् समास्थास्ये वैराटं रूपमुत्तमम् ततो वैराटरूपेण स दधार करेण तम् एकपादेन तस्थौ स काशीं तां रक्षितुं बलात् एकं पादं तु दैत्यस्य दधार मस्तके ततः उवाच दैत्यरे दैत्यवराच्चैवान्न ते मृतिः अतोऽस्मिन्नगरे तिष्ठ पर्वतेव सुनिश्चलः द्वारभूतपुरस्यास्य यतः पूर्वं दृशिस्तव दृष्टानां पीडको नित्यं नित्यं मे सान्निधिस्तव दैत्योऽपि परया भक्त्या तमेव वरमर्थयत् दैत्योवाच एवमेव सदा तिष्ठ स्थाप्य पादं मयि स्थिरम् मुनिरुवाच तथेति तमुवाचाथ स्थितः काश्यां विनायकः एवं दुरासदं चित्वा चकार पृथिवीं शिवाम् तस्मिन् कृत्वा पुष्पवृष्टिं प्रणम्य सम्प्रपूज्य च स्वस्वस्थानं गतदेवा मुनय स्वाश्रमाणपि अन्ये तमर्चन्ते पूर्णकामा भवन्ति ते एवं विनायकस्याथ काश्यां षट्पञ्चमूर्तयः तुण्डनाख्ये पुरे चापि एकपादविनायकः संहृत्य च विराट्रूपं सर्वकामप्रदस्थितः य इदं वरमाख्यानं शृणुयाद्भक्तिमान् नरः
सर्वान् कामान् अवाप्नोति गणेशं पदमिति च सर्वत्र जयमाप्नोति पुष्टिमारोग्यमेव च सर्वत्र जयमाप्नोति पुष्टिमारोग्यमेव च इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते दुरासदजयो नाम 42 अध्यायः।